सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। द्वितीयः श्लोकः। मिथ्याग्रहास्मि मतिरागविकोपभीतिरज्ञानवृत्तिमिति पञ्चविधां सृष्ट्वा उद्दामतामसपदार्थविधानदूनस्तेने त्वदीयचरणस्मरणं विशुध्ये। पदच्छेदः। मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिम् इति पञ्चविधां सः सृष्ट्वा उद्दामतामसपदार्थविधानदूनः तेने त्वदीयचरणस्मरणं विशुध्ये। अन्वयः। सः मिथ्याग्रहास्मि मतिरागविकोपभीतिः इति पञ्चविधाम् अज्ञानवृत्तिं सृष्ट्वा उद्दामतामसपदार्थविधानदूनः सन् विशुध्ये त्वदीयचरणस्मरणं तेने। अथ ब्रह्मणः तामससृष्टिम् आह। सः कमलभूः मिथ्याग्रहास्मि मति रागविकोपभीतिः। मिथ्याग्रहश्च अस्मिमतिश्च रागश्च विकोपश्च तेषां समाहारः। तं मिथ्याग्रहास्मि मति रागविकोपं तेन सहिता भीतिरिति विग्रहः आचार्यैः सूचितः। मध्यमपदलोपी समासः। मिथ्याग्रहः मिथ्याग्रहणम् असत्यग्रहणम् आत्मनः अन्यत्वेन प्रपञ्चस्य अस्तित्वं सत्त्वप्रतीतिः मिथ्याग्रहः। अस्मिमतिः अहंभावः शरीरादौ अहं मम इत्यभिमानः अस्मिमतिः देहे आत्मबुद्धिः। अस्मि इति अहमर्थे विभक्तिप्रतिरूपकम् अव्ययम्। रागः प्रीतिः सुखानुशयी रागः इति पातञ्जलयोगसूत्रे। उपभोगबुद्ध्या भोग्यवस्तुबुद्ध्या धनादिषु इच्छा तात्पर्यं रागः। तेषां धनादीनाम् अपहर्तरि कोपः विकोपः भवति। कामः प्रतिहतः क्रोधत्वेन परिणमते। कामात् क्रोधोऽभिजायते इति गीतायाम्। कामात् कुतश्चित् प्रतिहतात् मनोभङ्गः भवति चेत् क्रोधः अभिजायते। भीतिः भयम्। उपभोग्यवस्तूनां नाशादि संभावनायां जायमानो विकारो भीतिः तदा जनित भयं च इति। अनेन प्रकारेण पञ्चविधाम् अज्ञानवृत्तिं पञ्चप्रकाराम् अज्ञानवृत्तिम् अज्ञानकार्यं मिथ्याग्रहास्मि मति रागविकोपभीतिः इति आत्मस्वरूप अज्ञानवृत्तिं पातञ्जलयोगसूत्रमस्ति। अविद्यास्मिता रागद्वेषाभिनिवेशाः पञ्चक्लेशाः इति। अविद्या संसारबन्धं जनयति। एवम् अज्ञानवृत्तिं सृष्ट्वा निर्माय उद्दामतामसपदार्थविधानदूनः उद्दामं प्रभूतं यत् तामसपदार्थानां विधानं तेन दूनः दूनः संतप्तः। उद्दामं दाम्नः उद्गतं बन्धनरहितं स्वतन्त्रम् अतिशयेन इत्यर्थः। प्रबलानाम् उद्दामानां तामसपदार्थानां केवल तमोगुणकार्याणां मिथ्याग्रहादीनां विधानेन निर्माणेन दूनः क्षीणमानसः सन् केवल तमोगुणकार्याणां मिथ्याग्रहादीनाम् अनियन्त्रितनिर्माणेन खिन्नः सन् दुःखितः सन् विशुद्ध्यै पश्चात्तापविवशः सः अम्भोजयोनिः अज्ञानदूरीकरणाय त्वदीयचरणस्मरणं तेने
त्वदीयं चरणं भगवतः विष्णोः चरणारविन्दयोः अनुचिन्तनं तेने चक्रे कृतवान्। तनुविस्तारे इत्यस्मात् लिट्लकारे आत्मनेपदे प्रथमपुरुषे एकवचनं भगवत्पादारविन्दस्मरणम् अकरोत् इति। भगवद्ध्यानम् उपशान्तये कल्पते इति सूचयति। ससर्जाग्रे अन्धतामिस्रमथ तामिस्रम् आदिकृत् महामोहं च मोहं च तमश्च अज्ञानवृत्तयः इति भागवते। आदिकृत् स्रष्टा अग्रे आदौ अन्धतामिस्र अथ तामिस्र महामोहं च मोहं च तमः च ससर्ज एताः अज्ञानवृत्तयः इति भागवते। दृष्ट्वा पापीयसीं सृष्टिं न आत्मानं बह्वमन्यत भगवद्ध्यानपूतेन मनसा अन्यांस्ततो असृजत्। पापीयसीं सृष्टिं दृष्ट्वा आत्मानं स्वयं न बहुमन्यत अतः भगवद्ध्यानपूतेन परिशुद्धेन मनसा पश्चात् अन्यान् ततः सः असृजत्। ते के इति अग्रिमे श्लोके पश्यामः। सः ब्रह्मा मिथ्याग्रहः अस्मिमतिः रागः विकोपः भीतिः इत्येवं पञ्चप्रकाराणि अज्ञानकार्याणि सृष्ट्वा तादृशतामसपदार्थानां सृष्ट्या दुःखितः सन् स्वस्य अज्ञानस्य निवृत्तये भगवच्चरणारविन्दम् एव स्मृतवान् इति सारः। मिथ्याग्रहास्मिमतिरागविकोपभीतिरज्ञानवृत्तिमिति पञ्चविधां स सृष्ट्वा उद्दामतामसपदार्थविधानदूनस्तेने त्वदीयचरणस्मरणं विशुद्ध्यै। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः।